गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमथ साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमसा शिशिरीकृताशे प्रापूरयो मुरलिकां यमुनावनान्ते वनान्ते स्वरमण्डलाभिः स्वरमण्डलाभिः चयन्थमखिलं भुवनान्तरालं त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेहकृत्य निरताः तनयप्रसक्ताः कान्तोपसेवनपराश्च सरोरुहाक्षः सर्वं विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेताः काश्चिन्निजाङ्गपरिभूषणमाददाना वेणुप्रणादमुपकर्ण्य कृतार्थभूषाः मामागता ननु तथैव विभूषिताभ्यः तायेव संरुचिरे तव लोचनाय हारं नितम्बभुवि काचन धारयन्ति काची च कण्ठभुवि देवसमागता त्वां हारित्वमात्मजगनस्य मुकुन्दतुभ्यं व्यक्तम्बभाष इव मुग्धमुखीविशेषात् काचित्कुचे पुनरसज्जितकञ्चुलिका व्यामोहतः परमदूभिः अलक्ष्यमाणा त्वामाययौ निरुपमप्रणयाति भार राज्याभिषेकविधये कलशीधरेव काश्चित् गृहात् किल निरेतुमपारयन्त्यः त्वामेव हृदये सुदृढं विभाव्य देहं विधूय परचित्सुखरूपमेकं त्वामाविशन्परमिमा ननु धन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यो नार्यो गताः क्षणेन तम त्वं प्रकाश परमात्मा तनुं कतम चित्त चित्त एवहन्नमृतम श्रममश्नोइय अभ्यागता बिरबितो ब्रजसुंदरीबिहि मुग्धस्मितादवदनह करुणावलोकी निसीम कांति जलदिह त्वम वेक्षमानो ವಿಶ್ವೈಕೃರ ಮೇ ಪವನೇ ಶೋಗಾನ್ ನಾರಾಯಣ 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 நாராயண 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 ஸ்ரீ கிருஷ்ணாப்பணம்